नमस्कार मित्राणि, शुभ संध्या। तो ये खलु RST अर्थात् रेग्युलर हाईस्कूल टीचर शिक्षक परीक्षा निमित्तं ये सिद्धतां कुर्वन्ति तेषां कृते सम्प्रति वयं संस्कृतभाषाविज्ञानं सम्पर्के केचन महत्त्वपूर्णप्रश्नान् आलोचनां कुर्मः। यद्यपि इमे प्रश्नाः कदाचित् परीक्षादृष्ट्या अपि अत्यन्तं महत्त्वपूर्णाः भवन्ति। केवलं परीक्षादृष्ट्या इति न RST अग्रे अस्ति इति न, तेन सह यत् भवन्तः एकलव्यविद्यालयेषु अपि आवेदनं कुर्वन्ति तत्रापि अत्यन्तं महत्त्वपूर्णं भवति एव। तर्हि आरम्भं कुर्मः संस्कृतभाषा विज्ञानसम्पर्के। अद्य द्वितीयसत्रे पश्यामः। इतः पूर्वं प्रथमसत्रे वयं प्रायः 30 प्रश्नान् आलोचनां कृतवन्तः। अत्र इतोपि 30 प्रश्नान् आलोचयामः एव। ततः पूर्वं यदि अत्र भवन्तः संस्कृतशिक्षकनियुक्तिसम्पर्कीय सूचनां प्राप्तुम् इच्छन्ति तर्हि इन्स्टाग्राम् मध्ये अनुकरणं कुर्वन्तु। PDF आदिकं प्राप्तुं भवन्तः टेलिग्राम् मध्ये प्रविशन्तु एव। पश्यामः, अत्र प्रथमप्रश्नः भवति। प्रश्नः प्रायः हिन्दीभाषासु सन्ति एव, अतः हिन्दीभाषया एव सन्ति, अतः तत्र संस्कृतानुवादं कृत्वा वदामि एव। भाषायाः उत्पत्तिविषये समन्वयसिद्धान्तस्य प्रवर्तकः अथवा भाषाशास्त्री कः आसीत्? प्लेटो, हेनरी स्वीट अथवा जी रेवेस् अथवा न्वारे। एतेषु कः भवति? यः किं भवति? भाषा उत्पत्ति विषये समन्वयस्य सिद्धान्तस्य प्रवर्तकः आसीत्। प्लेटो, हेनरी स्वीट, जी रेवेस् अथवा न्वारे। पश्यामः चेत् अत्र सम्यक् विकल्पः किं भवति? अत्र समन्वयसिद्धान्तस्य प्रवर्तकः इत्युक्ते हेनरी स्वीट महोदयस्य एव एतत् उदाहरणं वा चिन्तितम् आसीत् एव। परवर्ती प्रश्नं पश्यामः। 35 प्रश्नः अस्ति। अग्रे वदति पुनश्च समानः अस्ति। रणन् सिद्धान्तस्य मूलप्रवर्तकः कः आसीत्? अथवा भवन्तः प्रश्नमपि द्रष्टुं शक्नुवन्ति। अयं प्रश्नः अपि आसीत् एव UP PGT 2010 मध्ये, पुनश्च UK टेट् इत्युक्ते उत्तराखण्ड टेट् 2011 मध्ये अपि प्रश्नेषु आसीत् एव। रूसो, प्लेटो, सुसल् मिल्स् अथवा न्यारो। वदामः अत्र सम्यक् विकल्पः किं भवति? रणन् सिद्धान्तस्य प्रवर्तकः कः इति सम्यक् विकल्पः अत्र भवति प्लेटो इति भवति। अत्र समीचीनविकल्पः एव। भवन्तः अपि अत्र स्वकीय उत्तराणि अपि भवन्तः अत्र कामेण्ट् बाक्स् मध्ये वदन्तु एव। तेन ज्ञायते अपि कति जनाः सक्रियतया पश्यन्ति अथवा कति जनानामपि परीक्षार्थमपि आग्रहः अस्ति इति। एतत् स्मरणे स्थापयन्तु। रणन् सिद्धान्तः भवति प्लेटो, पुनश्च समन्वयस्य सिद्धान्तः भवति हेनरी स्वीट इति। हेनरी स्वीट भवति समन्वयस्य सिद्धान्तः, स्मरणे स्थापयन्तु। पुनश्च रणन् सिद्धान्तस्य एव प्रवर्तकः भवति प्लेटो इति। परवर्ती प्रश्नः अस्ति, पश्यन्तु। हिन्दीभाषायाः उत्पत्तिः भवति। हिन्दीभाषा कुतः उत्पत्तिः भवति? वैदिकसंस्कृतात्, लौकिकसंस्कृतात्, सौरसेनी अपभ्रंशात् अथवा प्राकृतभाषात्। एवं 4 विकल्पाः सन्ति एव अत्र। हिन्दीभाषा उत्पत्तिः कुतः भवति इति भाषा सम्पर्के अत्र प्रश्नं करोति। अत्र UGC 2010 मध्ये आसीत् एव, क्षम्यताम् 11 मध्ये UGC यत् भवति UGC नेट्, तत्र एव किम् आसीत्? 2010 तमवर्षे एव, क्षम्यताम् 11तम वर्षे एव आसीत् एव। वैदिकसंस्कृते, लौकिकसंस्कृते, सौरसेनी अपभ्रंशे अथवा प्राकृते। कस्मात् भाषा, कस्याः भाषातः एव एतस्याः एव उत्पत्तिः अस्ति इति अत्र प्रश्नं करोति एव। वदामः सम्यक् विकल्पः किं भवति? शीघ्रं सम्यक् एव। तत्र हिन्दीभाषा उत्पत्तिविषये यदि वयं पश्यामः, तत्र हिन्दीभाषा उत्पत्तिः भवति सौरसेनी अपभ्रंशात् एव हिन्दीभाषा उत्पत्तिः भवति एव। वास्तविकताम् एतस्य हिन्दीभाषायाः मूलं किम् आसीत्? एव सौरसेनी इति भवति एव। अतः समुचितविकल्पः सौरसेनी इति एव शुद्धं भवति एव। परवर्ती प्रश्नं पश्यामः। मराठी निम्नलिखितेषु कस्य भाषापरिवारस्य अन्तर्गतः अस्ति? पाली, चीनी अथवा जर्मन् अथवा आधुनिकभारतीयभाषा। यत् मराठीभाषा अस्ति, महाराष्ट्रस्य प्रान्तस्य भाषा भवति मराठीभाषा। इत्युक्ते अस्माकं भारतीयभाषापरिवारस्य भागद्वयं भवति। एकं भवति आर्यभाषा, अपरम् एकं भवति द्राविडभाषा इति। द्राविडमध्ये भवन्तः द्रष्टुं शक्नुवन्ति 4 भाषाः सन्ति। कन्नड, मलयाळं, तेलुगु, एवं प्रकारेण 4 भाषाः सन्ति। अपरम् एका भाषा भवति मलयाळम् इति। इत्युक्ते पुनरेकवारं वदामि, मराठी इत्युक्ते द्राविडभाषासु के भवन्ति इत्युक्ते तेलुगु, तमिळ्, कन्नड, मलयाळम्। एतः
चतस्रः भवन्ति अस्माकं द्राविडभाषायाः अन्तर्भुक्ताः भवन्ति। अपरस्मिन् एकस्मिन् गणे किं भवति अस्माकं यत्किम् उच्यते आर्यभाषा इति। आर्यभाषा अपरस्मिन् गणे भवति एव। यथा आर्यभाषायाः अपि भागत्रयं भवति, यथा उत्तरीय, पूर्वीय, पश्चिमीय। अतः उत्तरीयक्षेत्रे किं भवति, हिन्दी आगच्छति, पुनश्च पूर्वीयक्षेत्रेषु बङ्गला, ओडिया, अहमिया, अग्रे अस्ति किं पश्चिमीयक्षेत्रेषु अत्र आगच्छति गुजराटी पुनश्च मराठी। इत्युक्ते गुजरातप्रदेशस्य भाषा गुजराटी, पुनश्च महाराष्ट्रप्रदेशस्य भाषा भवति मराठी इति। अतः मराठीभाषा कस्य भाषापरिवारस्य अन्तर्भुक्ता इत्युक्ते अत्र पाली नास्ति, जर्मन् नास्ति, चीनी नास्ति, अतः सम्यक् विकल्पः भवति आधुनिकभारतीयभाषा इति। परवर्ती प्रश्नः अस्ति आर्यभारतीयभाषा एतेषु किम् आर्यभारतीयभाषा अस्ति? पश्यन्तु वैदिकसंस्कृत, मराठी, मागधी, उडिया, चतुर्षु विकल्पाः सन्ति एव। वदामः अत्र सम्यक् विकल्पः किं भवति इति एकवारम्। एतेषु आर्यभारतीयभाषा अस्ति वैदिकसंस्कृत, मराठी, मागधी अथवा उडिया। पश्यामः चेत् किञ्चित् प्रश्ने एव दोषः अस्ति इति अहं भावयामि। यतोहि अत्र ये केऽपि विकल्पाः सन्ति ते सर्वे विकल्पाः प्रायः समानाः सन्ति एव। अतः अयं प्रश्नः एव विकल्पः एव प्रश्ने एव अशुद्धम् इति मम भावना भवति। प्रश्नः आसीत् 1997 तमे वर्षे UGC मध्ये 25 कोड् आसीत्, तत्रैव प्रश्नः आसीत् एतासु का भाषा इत्युक्ते आर्यभाषा परिवार सन्ति अस्ति इत्युक्ते ओडिया भाषा भवति आर्यभाषायाः अन्तर्भुक्ता अस्ति, मराठी भाषा अपि अस्ति। परवर्ती प्रश्नः शतं वर्गस्य भाषा एतासु का भवति? अत्र याः भाषाः सन्ति तेषु शतं वर्गस्य भाषा का अस्ति? अस्ति लेखारी, तोखारी, जर्मनिक्, आर्मीन् अथवा केलिस्टिक्। केल्टिक् इति अस्ति, किन्तु वास्तविकरूपेण तद् केल्टिक् इति न भवति, किं भवति तत्र कैलस्टिक् इति एव भवति। किञ्चित् शतं वर्गस्य भाषा एतासु का भवति इत्युक्ते आर्मीनी इति एका भाषा अस्ति, या भाषा शतं वर्गस्य एव अन्तर्भुक्ता भवति एव। परवर्ती प्रश्नं पश्यामः एव किम् अस्ति प्रश्नः। संस्कृतं कस्य भाषापरिवारस्य मुख्यभाषा अस्ति? भारत यूरोपीय परिवार, काकीसी परिवार, चीनी परिवार अथवा द्राविड परिवार? संस्कृतं कस्य परिवारस्य एका मुख्यभाषा अस्ति? भारत यूरोपीय परिवार, काकेसी परिवारः, चीनी परिवार अथवा द्राविड परिवार? वदामः शीघ्रम् अत्र संस्कृतं कस्य भाषापरिवारस्य अन्तर्भुक्ता अस्ति इति। सम्यक् एव अत्र भारत यूरोपीय परिवार यत् उच्यते किल किं भारोपीय परिवार, तस्य परिवारस्य एषा भाषा किं भवति मुख्यभाषा इति एव उच्यते, मुख्यभाषा भवति एव। अर्थात् संस्कृतभाषा अस्माकं भारोपीयभाषा अथवा भारत यूरोपीय परिवारस्य एव मुख्यभाषा अस्ति। परवर्ती प्रश्नः अस्ति पश्यन्तु। एषा भाषा विभक्तिप्रधानभाषा अस्ति, तुर्की, द्रविड, संस्कृत अथवा चीनी? प्रश्न 1998 तमे वर्षे UGC नेट् मध्ये आसीत्। एषा भाषा विभक्तिप्रधानभाषा अस्ति। किं सम्यक् उत्तरं वदामः एव अत्र? संशयः नास्ति एव, अस्माकं संस्कृते एव प्रायतः विभक्तीनामपि भिन्नं भिन्नं चिह्नानि भवन्ति एव, अन्यभाषासु तथा न दृश्यन्ते एव। अतः विभक्तिप्रधानभाषा एतासु का अस्ति इत्युक्ते संस्कृतमेव विभक्तिप्रधानभाषा भवतिरेव। अतः शुद्धम् उत्तरं, शुद्धं विकल्पम् अत्र किं भवति? विभक्तिप्रधानभाषा एतासु का इत्युक्ते संस्कृतमेव विभक्तिप्रधानभाषा भवतिरेव। परवर्ती प्रश्नः अस्ति इह एषा संश्लिष्टभाषा भवति। एतासु संश्लिष्टभाषा एतासु का भवति? द्राविड, चीनी अथवा ग्रीनलैंडीस् अथवा भारोपीय भाषा? संश्लिष्टभाषा अस्ति। 1998 तमे वर्षे UGC नेट् मध्ये प्रश्नः आसीत् एव। तद् सर्वम् एव वयं सङ्ग्रहं कृत्वा अन्वेषणं कृत्वा एव इदानीं वयं चर्चां कुर्मः। एतेषु संश्लिष्टभाषा का भवति इति प्रश्नं करोति एव। पश्यामः चेत् एतासु संश्लिष्टभाषा भवति भारोपीयभाषाः एव संश्लिष्टाः भाषा भवन्ति। सम्यक् विकल्पः भवति भारोपीयभाषा परिवार अथवा भारतस्य पुनः यूरोपीयप्रदेशस्य याः भाषाः सन्ति ताः भाषा किं भवति संश्लिष्टभाषा सन्ति। अतः समुचितविकल्पः अत्र भवति चतुर्थविकल्पः एव। परवर्ती प्रश्नं पश्यामः। परवर्ती प्रश्नः अस्ति पूर्वेभिः एतत् पदं प्रयोगः कस्यां भाषायां भवति? पूर्वेभिः एतत् पदं कस्यां भाषायां भवति? क्लासिकल संस्कृत मध्ये, वैदिक संस्कृत मध्ये अथवा पाली मध्ये अथवा प्राकृते एव? पूर्वेभिः एतत् पदस्य प्रयुक्तं कुत्र भवति इति प्रश्नं करोति एव।
वदामः अत्र सम्यक् विकल्पः किं भवति इति। सम्यक् एव भवन्तः एतद् पूर्वेभिः इति शब्दं भवन्तः वैदिकसंस्कृते द्रष्टुं शक्नुवन्ति वा। मुख्यरूपेण यदि भवन्तः एतत् पदं कुत्र अस्ति इति द्रष्टुम् इच्छन्ति तर्हि भवन्तः वैदिक यत् सूक्तः भवति अग्निसूक्तः, तत्र ऋग्वेदस्य अग्निसूक्तस्य द्वितीयमन्त्रे एव भवति। द्वितीयमन्त्रे एव तद् मन्त्रम् अहं तथा न स्मरामि। पूर्वेभिः इति पदं तत्र प्रयुक्तं भवति। पूर्वेभिः नूतनैः इति कं तत्र पदम् अस्ति एव। किं पदं तद् सम्यक् रूपेण मन्त्रं न स्मरामि, किन्तु प्रश्न किं तद् सूक्तस्य संख्यां स्मरामि, मन्त्रस्य संख्यां स्मरामि। अग्नि इत्यस्य एव द्वितीयमन्त्रः भवति एव। एतद् किं पूर्वेभिः इति पदं तत्र प्रथमपङ्क्तिमध्ये एव उल्लिखितम् अस्ति, किञ्चित् स्मरणे न आगच्छति एव। अतः पूर्वेभिः इति शब्दं कुत्र उल्लेखः भवति इत्युक्ते वैदिकसंस्कृते एव एषः पदम् एतत् पदं दृश्यते एव। परवर्ती प्रश्नः अस्ति, यः विभक्तिप्रथा समानप्रश्नः भारतद्वयम् आगच्छति किमर्थं? विभक्तिप्रधानभाषा भवति इत्युक्ते संस्कृतमेव विभक्तिप्रधानभाषा अस्ति। पुनरेकवारं तद्वय पदं प्रश्नमेव समानरूपेण आगच्छति, वारद्वयम् आगच्छति। सम्यक् अस्ति, संस्कृतं भवति। एतासु संश्लिष्टभाषा का अस्ति इत्युक्ते भारतीयभाषा, संश्लिष्टभाषा भवति। अग्रे परवर्ती प्रश्न, अरे भाई हाँ परवर्ती प्रश्न किञ्चित् परिवर्तितम् एव, क्षणम् एकं। संस्कृतभाषा अस्ति। प्रश्नं पश्यन्तु, एतत् प्रश्नं बहुषु परीक्षासु आगच्छति। UPGIC मध्ये आसीत्, UPGDC मध्ये आसीत्, CCSU MPHD मध्ये इत्युक्ते MPHD इत्युक्ते एजुकेशन् मध्ये खलु PhD कुर्वन्ति, तेषामपि परीक्षासु अपि आसीत् एव। अश्लिष्ट अयोग्यात्मकभाषा आसीत् अथवा श्लिष्टयोग्यात्मकभाषा, अयोग्यात्मकभाषा, पुनश्च प्रश्लिष्टः योग्यात्मकभाषा। संस्कृतभाषा वास्तविकरूपेण किम् अस्ति इति प्रश्नं करोति। अश्लिष्ट अयोग्यात्मकभाषा, श्लिष्टः योग्यात्मकभाषा अथवा अयोग्यात्मकभाषा अथवा प्रश्लिष्टः योग्यात्मकभाषा। वदामः वास्तविकरूपेण अत्र किं भवति। संस्कृतभाषा एका कीदृशी भाषा? वदामः सम्यक् विकल्पः किं भवति। सम्यक् एव, संस्कृतभाषा वास्तविकरूपेण अस्माकं श्लिष्टभाषा अस्ति, पुनश्च योग्यात्मकभाषा भवति। अतः सम्यक् विकल्पः अत्र भवति द्वितीयविकल्पः एव। परवर्ती प्रश्नः अस्ति, संस्कृतभाषा भवति प्रत्ययप्रधानम्, अयोग्यात्मकं, विभक्तिप्रधानम् अथवा समासप्रधानम्। किं सम्यक् उत्तरम् इति भवन्तः अपि द्रष्टुं वक्तुं शक्नुवन्ति। प्रत्ययः तु सर्वत्र भवति, सर्वासु भाषासु प्रत्ययः भवति एव। समासः अपि तथैव प्रतिभाषासु भवति, किन्तु विभक्ति इति प्रतिभाषासु तथा नास्ति एव। अतः किं भवति, अत्र सम्यक् विकल्पः भवति। यद् संस्कृतभाषा अस्माकं भवति, संस्कृतभाषा वास्तविकरूपेण अस्माकं किं भवति, विभक्तिप्रधानभाषा भवति एव। परवर्ती समय भवति एकाक्षरी भाषा। एतासु का भाषा अस्ति, या भाषा एकाक्षरी एव भवति। यथा किरीटार्जुनी इति बोधनसमये अहम् उक्तवान् एव, किरीटार्जुनीयम् एव किं भवति, एकाक्षरी श्लोकः एकम् अस्ति एव। यथा नकारस्य एव प्रयुक्तं कृत्वा एव सम्पूर्णश्लोकम् एव वयं पठितवन्तः। तद्वदेव एकाक्षरी भाषा एतासु का भवति, तुर्की, जर्मनी, चीन अथवा अवस्था इति चत्वारः विकल्पाः सन्ति एव। वदामः अत्र सम्यक् विकल्पः किं भवति इति। एतासु एकाक्षरी भाषा का भवति इति प्रश्नं करोति। सम्यक् एव, अत्र एकाक्षरी भाषा भवति चीनी भाषा। चीन प्रदेशस्य याः भाषाः सन्ति ताः भाषाः वास्तविकरूपेण एकपदयुक्तम् एव भवन्ति एव। अतः सम्यक् विकल्पः भवति चीनी भाषा इति। परवर्ती प्रश्नं पश्यन्तु, द्राविडभाषा भवति कीदृशी भाषा एका, अश्लिष्टयोग्यात्मिका अथवा श्लिष्टयोगात्मका, प्रश्लिष्टयोगात्मका अथवा अयोग्यात्मका। प्रश्नः आसीत् UGC 25 कोड् मध्ये 2000 वर्षे एव, 2000तमे वर्षे एव आसीत्। द्राविडभाषा इत्युक्ते भवन्तः ज्ञातुं शक्नुवन्ति, अत्र द्राविडमध्ये तेलुगु, तमिळ्, पुनश्च मलयालं, कन्नड, एताः चतस्रः भाषाः एव आगच्छन्ति एव। अतः एताः भाषाः कीदृशः भाषा इति अत्र प्रश्नं करोति एव। अश्लिष्टयोग्यात्मकः, श्लिष्टयोग्यात्मकः, प्रशिष्टयोग्यात्मकः अथवा अयोग्यात्मकः इति। वदामः अत्र सम्यक् विकल्पः किं भवति एकवारं। सम्यक् एव, अश्लिष्टयोग्यात्मकः एव भवति एव अस्माकं द्राविडभाषा इति। संस्कृतभाषा श्लिष्टयोगात्मकः एव भवति एव। परवर्ती प्रश्नं पश्यामः। परवर्ती प्रश्नः किम् अस्ति, शतं परिवारस्य भाषा अस्ति, एतेषु शतं परिवारस्य का भाषा भवति। कैलष्टिक्, पुनश्च तत्तु जानीमः एव, तत्र भागद्वयं भवति इति अस्माकं तु ज्ञानम् अस्ति एव। तत् एकं भवति शतं वर्गः, अपरम् एकं भवति केण्टं वर्गः इति। तत्र शतं परिवारस्य एतासु का भाषा अस्ति इति प्रश्नं करोति।
अत्र शतं वर्गेषु एव आगच्छति एव अस्माकम् अव्यस्ताभाषा इत्येव शतं वर्गस्य एव अन्तर्भुक्तो भवति एव। परवर्ती प्रश्नं पश्यामः। आकृतिमूलकवर्गीकरणम् इत्यस्य नाम्ना एव समाजे प्रसिद्धं भवति। आकृतिमूलकवर्गीकरणम् इति ध्वनिवर्गीकरणं, रूपात्मकम् अथवा अभिध्रातकम् इति चत्वारविकल्पाः सन्ति एव। वदामः अत्र सम्यक् विकल्पः किं भवति इति। सम्यक् एव तद् रूपात्मकम् इति एव प्रसिद्धं भवति एव। आकृतिमूलकं वर्गीकरणम् इत्यत्र तद् का नाम्ना एव प्रसिद्धं भवति इत्युक्ते रूपात्मकनाम्ना प्रसिद्धं भवति एव। परवर्ती अस्ति बृहत्कथा इति कथाग्रन्थस्य भाषा श्रूयते। बृहत्कथा इति तत्तु वयं जानीमः, एतदपि भवन्तः तत् कमेण्ट् बाक्स् मध्ये वदन्तु बृहत्कथायाः रचनाकारः कः इति। बृहत्कथा इत्यस्य रचनाकारः कः भवति इति। बृहत्कथा इति कथाग्रन्थः कया भाषया रचितम् अथवा कया भाषया रचितम् इति श्रूयते एव। अपभ्रंशः, सौरसेनी, मागधी अथवा पैशापि एव। तद् बृहत्कथा भवति कथासाहित्य, कथा यत् सागरं भवति कथायाः एव मूलग्रन्थमिति एव बहुनां मतं भवति। बृहत्कथा कया भाषया एव रचितम् अस्ति इति प्रश्नमस्ति एव। तद् बृहत्कथा यद् भवति तद् पैशाची भाषा एव वर्णनं भवति एव। परवर्ती प्रश्नः अस्ति, पश्यन्तु। प्रश्नः भवति तद् अयं प्रश्नः द्वयोः भाषया एव लिखितः भवति एव। किं भवति? अयोग्यात्मकभाषायाः उत्तम उदाहरणम् अस्ति। अयोग्यात्मकवर्गस्य प्रतिनिधिभाषा अस्ति इत्युक्ते समानप्रश्न उभयोत्र एव आवश्यकं भवति एव। प्रश्नः अपि UPGDC अथवा RPSC इत्यादि परीक्षासु अपि आसीत् एव। अयोग्यात्मकभाषायाः उत्तम उदाहरणम् एतेषु किं भवति? सुढानी, तोखारी, चीनी अथवा श्यामी। वदामः अत्र सम्यक् विकल्पः किं भवति? अयोग्यात्मकभाषायाः उदाहरणम् अथवा प्रतिनिधिभाषा अस्ति एव चीनी भाषा एव। तत् स्मरणे स्थापयन्तु, यत्र सम्यक् विकल्पः भवति चीनी भाषा इति। परवर्ती प्रश्नः अस्ति, अपभ्रंश अस्ति। UPCIC मध्ये आसीत् प्रश्न, UPGDC मध्ये आसीत्, JNU-MET मध्ये अपि प्रश्नोऽयम् आसीत् एव। अपभ्रंश वास्तविकरूपेण किम् अस्ति? प्राचीनभारतीयभाषाणाम् आर्यभाषा, नवीनभारतीयभाषा भारतीय आर्यभाषा अथवा द्राविडपरिवारस्य भाषा अथवा मध्यकालीनभारतीय आर्यभाषा। चत्वारि विकल्पाः सन्ति एव। वदामः अत्र यद् अपभ्रंश इति अस्ति, अपभ्रंश किम् इति वास्तविकरूपेण? भारतीय आर्यभाषा अथवा नवीन भारतीय आर्यभाषा अथवा द्राविड परिवार आर्यभाषा अथवा मध्यकालीन भारतीय आर्यभाषा। अतः सम्यक् विकल्पः अत्र भवति चतुर्थविकल्पः एव, मध्यकालीन भारतीय आर्यभाषा इत्येव सम्यक् उत्तरं भवति एव। परवर्ती प्रश्नः अस्ति, भाषावर्गीकरणस्य आधारः स्वीकृतः। भाषावर्गीकरणस्य आधारः कुत्र स्वीकृतः? कालः, प्रकृतिः, धर्मः, आकृतिः। भाषावर्गीकरणस्य आधारः स्वीकृतः। सम्यक् एव वदामः, कालः, धर्मः, प्रकृतिः अथवा आकृतिः। सम्यक् एव अत्र भाषावर्गीकरणस्य आधारः आकृतिः एव स्वीकृतः भवति एव। तुम अर्थक प्रत्यय अधिक उपलब्ध होता है। तुम अर्थक प्रत्ययः अधिक कुत्र उपलब्धः भवति इति, अधिक कुत्र उपलभ्यते इति। पालिभाषायां, प्राकृतभाषायां, वैदिकभाषायाम् अथवा लौकिकसंस्कृते एव। वदामः अत्र सम्यक् विकल्पः किं भवति? तुम अर्थक प्रत्यय अधिक उपलब्ध कुत्र भवति इति प्रश्नं करोति एव। सम्यक् एव वदामः शीघ्रं। तुमर्थक प्रत्ययः कुत्र व्यवह्रियते इत्युक्ते वैदिकसंस्कृते एव व्यवह्रियते एव। अतः सम्यक् विकल्पः भवति वैदिकसंस्कृते इति। परवर्ती प्रश्नः अस्ति 58 प्रश्नः, भारतीय आर्यभाषासु तद् प्राचीन भारतीय आर्यभाषा प्राचीनतम भाषा का अस्ति अथवा प्राचीनतम आर्यभाषा का इति प्रश्नं करोति। सम्यक् विकल्पः किं भवति? सम्यक् एव तत्र वैदिकसंस्कृतभाषा एव किं भवति? प्राचीन आर्यभाषासु अन्यतम एका भाषा अस्ति अथवा प्राचीनतम आर्यभाषा भवति एव। परवर्ती प्रश्नः अस्ति, पश्यन्तु। संयोगात्मकभाषा एतासु का भवति? आङ्ग्लं, चीनी, संस्कृतम् अथवा हिन्दी। संयोगात्मकं भाषा इति तत्र संयोग इति मुखात् आगच्छति एव। संयोगात्मकभाषा एतासु का भवति? आङ्ग्लं, संस्कृतं, चीनी अथवा हिन्दी। सम्यक् विकल्पः अत्र किं भवति? संस्कृतभाषा एव अस्माकं संयोगात्मकभाषा इति भवति एव। परवर्ती प्रश्नः अस्ति, किन्तु मेलनयुक्तम् अस्ति एव। यथा समीचीनं मेलनं चिनोतु एव, तालिकां चिनोतु एव। लोपः, चीनी, पुनश्च हकारः अथवा परिवारवर्गीकरणम्। एवम् अत्र चत्वारि विकल्पाः सन्ति। यथा तद्वदेव किम् अस्ति?
योग्यात्मकः, संघर्षी, जनरलोजिक क्लासिफिकेशन् अथवा ध्वनिपरिवर्तन हेतुः। वदामः अत्र सम्यक् विकल्पः किं भवति। अत्र पश्यन्तु, लोपः यद् अस्ति तद् ध्वनिपरिवर्तनहेतुः एव आवश्यकता भवति, अतः प्रथमविकल्पस्य उत्तमम् उत्तरं भवति विकल्पः डी एव। अनन्तरं चीनी इति पश्यन्तु, चीनी भाषा एका अयोग्यात्मकभाषा भवति एव। परवर्ती समये पश्यन्तु, अग्रे वदति यत् हकार अस्ति सः संघर्षी भवति। अनन्तरं परिवारवर्गीकरणं किम् अस्ति, जनरलोजिक क्लासिफिकेशन् इति एव आगच्छति। अतः सम्यक् विकल्पः अत्र किं तद्वदेव भवति। पश्यन्तु, कस्य चतुर्थम् इति आगच्छति, अतः ए ऑप्शन एव सम्यक् अत्र भवति एव। आवश्यकतास्थाने एतद् पौज् कृत्वा किञ्चित् पश्यन्तु एव। परवर्ती प्रश्नः अस्ति, पश्यन्तु, अधोनिर्दिष्टेषु वियोगात्मकभाषा का भवति। एतासु वियोगात्मिका का अस्ति। वियोगात्मिका भवति एव हिंदी भाषा एव। अत्र सम्यक् विकल्पः भवति वियोगात्मकभाषा हिंदी भाषा इति भवति एव। अन्तिमप्रश्नः अस्ति, पश्यन्तु, अद्यतन भारतीय आर्यभाषायाः अवस्था सन्ति। भारतीय आर्यभाषायाः अवस्था सन्ति चतस्रः, तिस्रः, पञ्च अथवा षड् एवं प्रकार विकल्पः भवति। भारतीय आर्यभाषायाः अवस्था सन्ति कति इति, इत्युक्ते भारतीय आर्यभाषायाः तत्र अवस्था भवन्ति तिस्रः इति। एकं भवति उत्तरीयः, पूर्वीयः, पुनश्च पश्चिमीयः इति। एवं प्रकार त्रिषु भागेषु भारतीय आर्यभाषायाः एव अवस्था भवति एव। मित्राणि, एतद् अद्यतन अस्माकं चर्चासत्रमासीत्। भाषाविज्ञानसम्पर्के चर्चां कृतवन्तः। अग्रे पुनश्च मिलामः। तावत्पर्यन्तं विरमामि। जयतु भारतं, वदतु संस्कृतं, वन्दे मातरं। धन्यवाद, शुभरात्रि। पुनः श्वः मिलामः। कथम् आसीत् सत्रं, कामेण्ट् बाक्स् मध्ये अवश्यं वदन्तु।